अथ हनुमद्भुजङ्गम्। प्रपन्नाङ्गरागम् प्रभाकाञ्चनाङ्गम् जगद्भीतिशौर्यम् तुषाराद्रिधैर्यम् तृणीभूतहेतिम् रणोद्यद्विभूतिम् भजे वायुपुत्रम् पवित्राब्जमित्रम् भजे रामरम्बावली नित्यवासम् भजे बालभानुप्रभाचारुभासम् भजे चन्द्रिकाकुन्दमन्दारहासम् भजे सन्ततम् रामभूपालदासम् भजे लक्ष्मणप्राणरक्षादिदक्षम् भजे तोषितानेकगीर्वाणपक्षम् भजे घोरसङ्ग्रामसीमाहताक्षम् भजे नाम रामानि सम्प्राप्तरक्षम् करालाट्टहासम् क्षितिक्षिप्तपादम् कनक्रान्तभृङ्गम् कटिस्थोरुजङ्घम् वियद्व्याप्तकेशम् भुजाश्लेषितास्मम् जयश्रीसमेतम् भजे रामदूतम् चलद्वालघातभ्रमच्चक्रवाकम् कठोराट्टहासम् प्रभिन्नाब्जजाण्डम् महासिंहनादाद्विशीर्णत्रिलोकम् भजे चाञ्जनेयम् प्रभुम् वज्रकायम् रणे भीषणे मेघनाथे सनाथे सरोषम् समारोपिते मित्रमुख्ये खगानाम् गणानाम् सुराणाम् च मार्गे नटन्तम् महान्तम् हनूमन्तमीडे कनद्रत्नजम्भारिदम्बोलिधारा कनद्दन्तनिर्धूतकालोग्रदन्तम् पताकादिभीताब्धिभूताधिवासम् रणक्षोणिताक्षम् भजे पिङ्गलाक्षम् महाग्राहपीडाम् महोत्पातपीडाम् महारोगपीडाम् महातीव्रपीडाम् हरन्त्याशु ते पादपद्मानुरक्ता नमस्ते कपिश्रेष्ठ रामप्रियाय सुधासिन्धुमुल्लङ्घ्य नागप्रदीप्ताः सुधा चौषधीस्थाः प्रगुप्तप्रभावाः क्षणे द्रोणशैलस्य पृष्ठे प्ररूढाः त्वया वायुसूनोऽखिलानीयदग्धाः समुद्रम् तरङ्गादिरौद्रम् विनिद्रम् विलङ्घ्योरुजङ्गास्तुतो मत्यसङ्घैः निरातङ्गमाविश्य लङ्काम् विशङ्को भवानेव शीतादिशोकापहारी महायोगिनो ब्रह्मरुद्रादयो वा न जानन्ति तत्त्वम् निजम् राघवस्य कथम् ज्ञायते मादृशैर्नित्यमेव प्रसीद प्रभो मारुते ते नमस्ते। नमस्ते महासत्त्ववाहाय तुभ्यम् नमस्ते महावज्रदेहाय तुभ्यम् नमस्ते सदा पिङ्गलाक्षाय तुभ्यम् नमस्ते सदा रामभक्ताय तुभ्यम् नमस्ते सदा ब्रह्मचर्याय तुभ्यम् नमस्ते सदा वायुपुत्राय तुभ्यम् नमस्ते सदा पिङ्गलाक्षाय तुभ्यम् नमस्ते सदा रामभक्ताय तुभ्यम् हनूमद्भुजङ्गप्रयातम् प्रभाते प्रदोषेऽपि वाचार्धरात्रेऽपि मर्त्यः पठन् भक्तियुक्तः प्रमुक्ताघजालः नमः सर्वदा रामभक्तिम् प्रयाति।